अष्टाविंशः सर्गः वनदुःख प्रतिबोधनम् सैवं ब्रुवतीं सीतां धर्मज्ञो धर्मवत्सलः न नेतुं कुरुते बुद्धिं वने दुःखानि चिन्तयन् सान्त्वयित्वा पुनस्तां तु बाष्पपर्याकुलेक्षणां निवर्तनार्थे धर्मात्मा वाक्यमेतदुवाचः सीते महाकुलीनासि धर्मे च निरता सदा इहाचरस्वधर्मं त्वं यथा मे मनसः सुखं सीते यथा त्वां वक्ष्यामि तथा कार्यं त्वया बले वने दोषाहि बहवः वदतस्तान्निबोध मे सीते विमुच्यतामेषा वनवासकृता मतिः बहुदोषं हि कान्तारं वनमित्यभिधीयते हितबुद्ध्या खलु वचग मयैतदभिधीयते सदा सुखं न जानामि दुःखमेव सदा वनम् गिरिनिर्जरसम्भूता गिरिकन्दरवासिनां सिंहानां निनदा दुःखाः श्रोतुं दुःखमतो वनं क्रीडमानाश्च विश्रब्धाः मत्ता शून्ये महामृगाः दृष्ट्वा समभिवर्तन्ते सीते दुःखमतो वनम् सग्राहा सरितश्चैव पङ्कवत्यः सुदुस्तराः मत्तैरपि गजैर्नित्यम् अतो दुःखतरं वनम् लताकण्ठकसङ्कीर्णाः कृकवाकूपनादिताः निरापाश्च सुदुर्गाश्च मार्गा दुःखमतो वनम् सुप्यते पर्णशय्यासु स्वयं भग्नासु भूतले रात्रिषु श्रमखिन्नेन तस्माद्दुःखतरं वनम् अहोरात्रं च सन्तोषक कर्तव्यो नियतात्मना फलैर्वृक्षावपतितैः सीते दुःखमतो वनम् उपवासश्च कर्तव्यः यथा प्राणेन मैथिली जठाभारश्च कर्तव्यः वल्कलाम्बरधारिणा देवतानां पितॄणां च कर्तव्यं विधिपूर्वकं प्राप्तानामतिथीनां च नित्यश प्रतिपूजनं कार्यस्त्रिरभिषेकश्च काले काले च नित्यशः चरता नियमेनैव तस्माद्दुःखतरं वनम् उपहारश्च कर्तव्यः कुसुमै स्वयमाहृतैः आशेण विधिना वेद्यां बाले दुःखमतो वनम् यथा लब्धेन सन्तोषः कर्तव्यस्तेन मैथिली यथा हारैर्वनचरैः नित्यं दुःखमतो वनम् अतीव वातास्तिमिरं बुभुक्षा चात्र नित्यशः भयानि च महान्त्यत्र ततो दुःखतरं वनम् सरीसृपाश्च बहवः बहुरूपाश्च भामिनी चरन्ति पृथिवीं दर्पात् ततो दुःखतरं वनम् नदीनिलयना सर्पाः नदीकुटिलगामिनः तिष्ठन्त्यावृत्य पन्थानं ततो दुःखतरं वनम् पतङ्गावृश्चिका कीटाः दंशाश्च मशकैः सह बाधन्ते नित्यमबले तस्माद्दुःखतरं वनम् द्रुमाकण्टकिनश्चैव कुशकाशाश्च भामिनी वने व्याकुलशाकाग्राः तेन दुःखतरं वनम् कायक्लेशाश्च बहवः भयानि विविधानि च अरण्यवासे वसतः दुःखमेव ततो वनम् क्रोधलोभौ विमोक्तव्यौ कर्तव्या तपसे मतिः न भेतव्यं च भेतव्ये नित्यं दुःखमतो वनम् तदलं ते वनं गत्वा
क्षमं नहि वनं तव विमृशन् निह पश्यामि बहुदोषकरं वनं वनं तु नेतुं न कृतामतिस्तदा बभूव रामेण यदा महात्मना न तस्य सीता वचनं चकार तत् ततो ब्रवीद् राममिदं सुदुःखिता। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशति सहस्रिकायां संहितायां अयोध्याकाण्डे वनदुःख प्रतिबोधनं नाम अष्टाविंशः सर्गः।